नमस्कार हा चरण व्यास रङ्गमञ्च परिवारद्वारा आयोजित गीताजीना श्लोक स्पर्धा मा प्रस्तुति रजू श्रीभगवान् श्री उद्वस्थं प्राहुर व्ययं छन्दासि यस्य पर्णानि यसंवेद सवेदवित् अधोधं प्रसृतास्तस्य शाखा गुणा प्रवृद्धा विषय प्रवाला आधामूल्लान्यनुसन्तितानि कर्मानुबन्धीनि मनुष्यलोके न रूपमश्रे हतथोपलभ्यते नान्तो न ना चार्दी न च सम्प्रतिष्ठम् आश्वासमेनं सुविरूढमूला सङ्गस्रेण दढेन चित्वा तत पदं परिमार्गितव्यं यस्मिन् गताना न निवर्तन्ति भूय त्वमेव चाध्यं पुरुषं प्रभद्ये यत प्रसुता पुराणी निर्मानमोहाचितसङ्गदोषा आध्यात्मनित्या विनिवृते कामा दं विमुक्ता सुखदुःखसंज्ञे गच्छन्त्यमूढा पदमाव्ययं तत् न तदभासयते सूर्यो न शशाङ्को न पावकं यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममेवांशो जीवलोके जीवभूतसनातन मनःस्रष्ठानेन्द्रियाणि प्रकृतिस्थानिकर्षति शरीरं यच्चाप्युत्कामतिश्वर, यच्चाप्युत्कामतीश्वर तानि संयाति वायुर्गन्धो निवासयत् क्षोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाया मनश्चाय विषयानुपसेवते उत्क्रामन्तं स्थितं वापि हुज्यानं वा गुणावितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषा यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितम् यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त चेतसं यदादित्यगतं तेजो जगद्भासयतेऽखिलं यश्चन्द्रामसि यच्चाग्नो ततेजो विद्धिमामकं गामाविश्य च भूतानि धारयाम्यहमोजां पूष्णामि चौषधी सर्वा सोमो भूत्वा रसात्मघ अहं वैश्वानरो भूत्वा प्राणिना देहमाश्रिता प्राणापानसमायुक्ता प्रचाम्यन्यं चतुर्विधं सर्वशचाहं हृदि सन्निविष्टो च वेदेष्व रहमेव वेद्यो वेदान्तकृदवेदविदेव चाहम् द्वाविमो पुरुषो लोके क्षरच्वाक्षर एव च क्षरः सर्वाणि भूतानि कुटस्थोऽक्षर उच्यते